श्रीमन्नारायणीयम् दशकम् 51। कदाचन व्रजशिशुभिः समम् भवान् वनाशने विहितमतिः प्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितम् त्रिभुवनपावनम् व्रजः महर्षयः पुलकधरैः कळेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वलेतले पशून् विभो भवति समम् कुमारकैः अघासुरोऽन्यरुण दघाय वर्तनीम् भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनोर्गुहान्निभ प्रसारितप्रथितमुखस्य कानने मुखोदरम् विहरण कौतुकाद्गदाः कुमारकाः किमपि विदुरगे त्वयि प्रमादतः प्रविशति पन्नगोदरम् क्वथत्तनौ पशुपकुले सवात्सके इदन्विदम् त्वमपि विवेशितः प्रभो सुहृज्जनम् विशरणमाशु रक्षितुम् गळोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतम् भवान् विदलित कण्ठमण्डलो विमोचयन् पशुपशून् विनिर्ययौ क्षणम् दिवि त्वदुपगमार्थमास्थितम् महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थलेन ऋतुरथो जगुस्सुराः अविस्मयेः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरलीपितम्बके निवेशयन् कवलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजित्रिदशगणैर्मुदानुतः सुखाशनम् विहतव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदा प्रपाहि माम्। श्रीहरये नमः।